निर्दग्धपक्षः पतितो विन्ध्येऽहं वानरर्षभाः अहमस्मिन् वसन् भ्रातुः प्रवृत्तिं नोपलक्ष्ये। पदच्छेदः। पतितो विन्ध्येऽहं। पतितः अधिकं विन्ध्ये अधिकम् अहम्। अहमस्मिन्। अहम् अधिकम् अस्मिन्। नोपलक्ष्ये। न अधिकम् उपलक्ष्ये। विग्रहः। निर्दग्धपक्षः। निर्दग्धौ पक्षौ यस्य सः। वानरर्षभाः। वानराः ऋषभाः इव। अन्वयः अर्थः। हे वानरर्षभाः भोः वानरश्रेष्ठाः। निर्दग्धपक्षः भस्मीकृतपक्षः क्लुष्टपत्रः। अहम्। अहं सम्पातिः। विन्ध्ये। विन्ध्यपर्वते। पतितः निपतितः। अस्मिन् एतस्मिन्। वसन् निवसन् वासं कुर्वन्। अहम्। अहं भ्रातुः सोदरस्य जटायुषः प्रवृत्तिं वार्तां न उपलक्ष्ये न जानामि। सारांशः। हे कपिवीराः भस्मीकृतपक्षः अहं विन्ध्ये पतितः अस्मिन् विन्ध्यपर्वते वसन् अहं मम सोदरस्य जटायुषः कामपि वार्तां न जानामि।